मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालनश्चे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालनश्चे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं क्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं भक्षज्वाला जिह्वे करालदोषे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट्टा ॐ मां ह्रीं क्लों क्षं ह्रां क्रीं ह्रीं
वक्षद्वारादित्ये करालदंशे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट् स्वाहा ॐ मां ह्रीं क्लीं क्षं ह्रां क्रीं ह्रीं वक्षद्वारादित्ये करालदंशे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट् स्वाहा ॐ मां ह्रीं क्लीं क्षं ह्रां क्रीं ह्रीं वक्षद्वारादित्ये करालदंशे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट् स्वाहा ॐ मां ह्रीं क्लीं क्षं ह्रां क्रीं ह्रीं वक्षद्वारादित्ये करालदंशे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट् स्वाहा ॐ मां ह्रीं क्लीं क्षं ह्रां क्रीं ह्रीं वक्षद्वारादित्ये करालदंशे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट् स्वाहा ॐ मां ह्रीं क्लीं क्षं ह्रां क्रीं ह्रीं वक्षद्वारादित्ये करालदंशे प्रत्यङ्गिरे भद्रकाली क्षं ह्रां क्रीं ह्रीं हुं फट् स्वाहा